पूर्वं वयम् इष्टकरणकल्पने सूत्रं दृष्टवन्तः। अद्य वयं विषमचतुर्भुजे फलानयने करणसूत्रं द्रक्ष्यामः। तर्हि अत्र सूत्रमस्ति त्रस्रेतुकर्णोभयदस्थिते ये तयोः फलैक्यं फलमत्र नूनं। नाम कर्णस्य उभयतः किं त्रस्रद्वयं भवति, एकमत्र एकमत्र। तर्हि त्रस्रस्य उभयतः नाम एषः प्रयोगः उभयतः नाम एकत्र न, उभयतः इत्युक्ते द्वयोः अपि यत् तस्य पृष्ठमस्ति तत्र ये त्रस्रे स्थिते तयोः फलैक्यं नाम क्षेत्रफलस्य ऐक्यम् अत्र फलं स्यात्, क्षेत्रफलं स्यात्। तर्हि अत्र सप्तसप्तति लम्बः इत्यादि अस्य क्षेत्रफलं लब्धं। तथैव अस्य कृते सति अस्य कृत्वा लब्धं एतयोः अधुना ऐक्यं कार्यम्। अस्य ऐक्यं कृत्वा एतयोः ऐक्यं तद् ऐक्यं कृत्वा लब्धं अस्माकम् अत्र विषमचतुर्भुजे फलम् अस्ति। तर्हि पुनः एकवारं पश्यामः। अस्य कर्णस्य उभयतः स्थिते ये त्रस्रे तयोः फलस्य क्षेत्रफलस्य ऐक्यम् अत्र क्षेत्रफलं स्यात्। तर्हि अग्रिमपर्याये वयं समानलम्बे आबाधादिज्ञानाय करणसूत्रं द्रक्ष्यामः। नमो नमः।